त्वयलयवेस्यदे सर्वं जगदिदं त्वयि प्रत्येदे त्वं भूमिराभो नलो निलो नवः त्वं चत्वात् परिविदावधानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं सत्यत्रयात्मकः त्वं योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुपराभवो गणादिं पूर्वमुच्चार्य वरुणादेः स्तननन्दनम् अनुस्वारपरधरार्धेन्दुरसिदं ददा तारेण रुक्तं येन तव मनुस्वरूपं ककारं पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरन्तररूपं नारसन्तानं सौम्यदा सन्धिः सैसा गणेश विद्याः कणहरिः निजद्गायत्री सन्तः श्रीमहागणपतिर्देवता एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं बिभ्राणं पाशमङ्कुशम् अभयं वरदं हस्ते ददानं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धालिप्ताङ्गं रक्तपुष्पे सुभूषितं भक्तार्कम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सञ्जातं